श्री परमात्मने नमः। यथार्थ गीता श्रीमद्भगवद्गीता अथ 12 एकादशाध्यायस्य अवसाने योगेश्वरेण श्रीकृष्णेन भूयः भूयः सबलं समुद्घोषितं यत् अर्जुन, अल्पकालात् पूर्वं त्वया मम यन् विराटं स्वरूपमवलोकितं तत्स्वरूपं त्वत्तः अतिरिक्तं न केनापि निरीक्षितं, भविष्येऽपि न कोऽपि द्रक्ष्यति। अहं न तपसा न यज्ञेन न दानेन च द्रष्टुं सुलभः अस्मि, किन्तु अनन्य भक्ति माध्यमेन अर्थात मदतिरिक्तं कुत्रापि श्रद्धा न स्खलेत्। निरन्तरं स्रवत्तैलधारा सन्निभं मम चिन्तनद्वारेण साध्वनेन प्रकारेण यथा त्वम् अवलोकितवान् अहं प्रत्यक्षदर्शनाय प्रत्यक्षम् अवबोधाय प्रवेशाय च सुलभोऽस्मि। अतः अर्जुन, अनवरतं मम चिन्तनं विधेहि, भक्तो भव। अध्यायस्य अन्ते तेनोक्तं यत् अर्जुन, मम द्वारेण निर्धारितं कर्म सम्पादय, मत्परमः अर्थात् अपितु मयि परायणो भूत्वा मामेव चिन्तय। अनन्यभक्तिरेव लक्ष्यप्राप्तेः साधनमस्ति। एवं स्थितौ अर्जुनस्य प्रश्नः स्वाभाविकः आसीत् यत् ये अव्यक्तमक्षरम् उपासते ये च सगुणं नामरूपसहितं भवन्तम् उपासते इति उभयप्रकारकोपासकमध्यतः क उपासकः श्रेष्ठः। अत्र अर्जुनः प्रश्नमिमं तृतीयवारे प्रस्तौति। तृतीयाध्यायेऽपि पार्थः कथितवान् आसीत् यत् भगवन्, यदि निष्कामकर्मयोगापेक्षया भवते सांख्ययोग एव श्रेयस्करः अस्ति, तर्हि भवान् मां भयङ्करे कर्मणि किमर्थं नियोजयति? अस्य प्रश्नस्य समाधाने श्रीकृष्णेनोक्तमासीत्, अर्जुन, निष्कामकर्मपथः प्रियः भवेत् अथवा ज्ञानपथः प्रियो भवेत्। उभाभ्यां दृष्टिभ्यां तु कर्मविधानस्य प्राशस्त्यं प्रमुखमस्ति। एवं सत्यपि य इन्द्रियाणि हठपूर्वकं निरुध्य मनसा विषयस्य स्मरणं करोति स दम्भाचरणः अस्ति, ज्ञानी नास्ति। अतः अर्जुन, त्वं कर्म कुरु। कीदृशं कर्म करणीयं? तर्हि नियतं कुरु कर्मत्वं नाम निर्धारितकर्म विधेहि। निर्धारितं कर्म किमस्ति? तदोक्तं यज्ञस्य प्रक्रिया एव एकमात्रं कर्म अस्ति। यज्ञस्य विधिं वर्णितवान्। आराधना चिन्तनस्य यः विधिविशेषः अस्ति, परमे परमात्मनि प्रवेशप्रदायिनी प्रक्रियास्ति। यदा निष्कामकर्ममार्गे ज्ञानमार्गे च उभयत्र कर्मविधानमस्ति, क्रिया तु एकैव, तदा तु मार्गद्वये कीदृशः अन्तरः? भक्तः कर्माणि समर्प्य इष्टाश्रितो भूत्वा यज्ञार्थं कर्मणि प्रवर्तते, अपरस्तु सांख्ययोगी स्वशक्तिं नाम स्वबलं संधाय तस्मिन्नेव कर्मणि प्रवृत्तो भवति, पूर्णश्रमं करोति। पंचमाध्याये अर्जुनः पुनः अप्राक्षित्, भगवन्, कदाचित् सांख्यमाध्यमेन कर्मविधानस्य प्रशंसां करोति, कदाचित् तु समर्पणमाध्यमेन
निष्कामकर्मयोगं प्रशंसति इति उभयोः मध्ये कोऽस्ति श्रेष्ठः? इयत् यावत् अर्जुनः ज्ञातवान् आसीत् यत् कर्म उभयदृष्ट्या करणीयम् अस्ति, पुनरपि उभयोर्मध्यतः श्रेष्ठमार्गं चेतुं समीहते। श्रीकृष्णः समवोचत्, अर्जुन, उभाभ्यां दृष्ट्या कर्मणि प्रवृत्तिं कामयमाना माम् एव प्राप्नुवन्ति, किन्तु सांख्यमार्गापेक्षया निष्कामकर्ममार्गः श्रेष्ठः अस्ति। निष्कामकर्मयोगानुष्ठानं विना न कोऽपि भवति योगी न च ज्ञानी। सांख्ययोगस्तु दुष्करः अस्ति, तस्मिन् अधिकं काठिन्यं वर्तते। अत्र तृतीयवारेपि अर्जुनः अमुम् एव प्रश्नं प्रास्तौत् यद् भगवन्, भवति अनन्यभक्त्या संलग्नेषु अव्यक्ताक्षरोपासनायां, नाम सांख्यमार्गेण ये संलग्नाः सन्ति तयोः उभयोः मध्ये कः उत्तमः? अर्जुन उवाच। एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते, ये चाप्यक्षरमव्यक्तम् तेषां के योगवित्तमाः। एवं अर्थात् अनेन प्रकारेण साम्प्रतमेव यः विधिः उक्तः भवता साध्वनेन विधिना अनन्यभक्त्या भवच्छरणं गृहीत्वा भवति निरन्तरं संलग्नाः सम्यग्रूपेण भवन्तम् उपासते। अपरे च भवच्छरणं नाङ्गीकृत्य स्वतन्त्ररूपेण स्वशक्तिम् अनुसृत्य अक्षयमव्यक्तं स्वरूपं ये भजन्ति, यस्मिन् भजने भवति भवतः स्थितिः इत्युभयप्रकारयोः भक्तयोः अधिकोत्तमयोगवेत्ता कोऽस्ति? अत उपरि योगेश्वरः कृष्णः प्रभाषते। श्रीभगवानुवाच। मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते, श्रद्धया परयोपेता ते मे युक्ततमा मताः। अर्जुन, मनोमयी कृतैकाग्राः निरन्तरं मयि लीनाः ये भक्तजनाः परमेण सम्बन्धकर्तारः श्रेष्ठश्रद्धया युक्ताः माम् उपासते, ते योगिषु अपि मम प्रियाः सन्ति। अत्युत्तमाः योगिनः मे मान्याः सन्ति। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते, सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम्, संयम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। ये पुरुषाः इन्द्रियसमुदायं सम्यग्रूपेण संयतं कृत्वा मनसो बुद्धेश्च चिन्तनात् अत्यन्तं परमं सर्वव्यापिनं
अकथनीयस्वरूपं सदैकरसं नित्यम् अचलम् अव्यक्तम् आकाररहितम् अविनाशिनं ब्रह्मोपासते समस्त जीवानां हितेषु रताः सन्तः सर्वेषु परमात्मभावम् अनुभवन्तः योगिनः माम् एव प्राप्ताः भवन्ति। ब्रह्मणः उपर्युक्तविशेषणं मत्तः पृथग् नास्ति, किन्तु क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते। तस्मिन् अव्यक्तपरमात्मनि आसक्तचेतसां पुरुषाणां साधने विशेषक्लेशः अस्ति। कुतो हि देहाभिमानमानिभिः अव्यक्तप्राप्तिः क्लेशेन सम्भाव्यते। यावत् देहाभिमानस्तिष्ठति तावत् अव्यक्तस्य प्राप्तिः बहु दुष्करा भवति। योगेश्वरः श्रीकृष्णः सद्गुरुः आसीत्। अव्यक्तपरमात्मतत्त्वं तस्मिन् व्यक्तमासीत्। स कथयति, यन्महापुरुषस्य शरणम् अनङ्गीकृत्य यः साधकः स्वशक्तिं समवबोधयन् अग्रे संवर्धते, यत् अहम् अस्याम् अवस्थायाम् अग्रे चलित्वा ताम् अवस्थां प्राप्स्यामि, अहम् स्वकीयम् एव अव्यक्तं शरीरं प्राप्तः भविष्यामि, तन्मदीयमेव रूपं भविष्यति, अहं तदेवास्मि, एवं प्रकारेण चिन्तयन् प्राप्तेः प्रतीक्षाम् कुर्वन् स्वशरीरमेव सोऽहं कथयितुम् आरभते। अस्मिन् मार्गे सर्वाधिकेयं बाधा विद्यते। स दुःखालयम् अशाश्वतम् इत्यत्रैव अटित्वा भ्रमित्वा स्थिरो भवति। किन्तु यः मम शरणमुपलभ्य साधनायां प्रवर्तते सः ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते। यो मयि परायणो भूत्वा सम्पूर्णकर्माणि अर्थात् आराधनां मयि समर्प्य अनन्यभावेन योगेन अर्थात् आराधना प्रक्रिया माध्यमेन निरन्तरं ध्यायन् भजते, तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। केवलं मयि समर्पितचित्तानां तेषां भक्तानाम् अहं मृत्युसंसारात् शीघ्रमेवोद्धारकर्ता भवामि। एवं प्रकारेण चित्तार्पणस्य प्रेरणायां विधौ च योगेश्वरः प्रकाशं प्रसारयति। मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अतएव अर्जुन, त्वं मयि मनः नियोजय, मयि बुद्धिं च संयोजय, अतोपरान्तं त्वं मयि एव निवासं करिष्यसि, नात्र मनागपि सन्देहः। मनः बुद्धिं च न योक्तुं शक्नुयाः
तदा अर्थात अर्जुनः पूर्वमुक्तवान् आसीत् यत् मनसः अवरोधनं वायोः वेगवत् दुष्करं मन्ये। अत उपरि योगेश्वरः प्रतिपादयति अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। यदि त्वं मनो मयि निश्चलरूपेण योक्तुं नास्ति समर्थः तदा अर्जुन योगाभ्यासेन द्वारा मां प्राप्तं कर्तुमिच्छां विधेहि। अर्थात यत्रापि चित्तं धावेत् ततः समाकर्ष्य तत् आराधनायां चिन्तनक्रियायां विनियोजनस्य नाम अभ्यासः अस्ति। यदिदमपि कर्तुं न पारयेः अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। यदि त्वम् अभ्यासेऽपि समर्थः नासि तदा केवलं मदर्थं कुरु कर्म, अर्थात आराधना विधाने तत्परो भव। अनेन प्रकारेण मम प्राप्त्यर्थं कर्माणि कुर्वन् त्वं मम प्राप्तिरूपां सिद्धिम् एव प्राप्स्यसि। अर्थात अभ्यासेनापि न पारप्राप्तिः, तदा साधनापथे संलग्नः एव भव। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। यदिदमपि कर्तुम् असमर्थः असि तर्हि सम्पूर्णकर्मफलं त्यक्त्वा अर्थात लाभालाभयोः चिन्ताम् उन्मुच्य मद्योगाश्रितो भूत्वा अर्थात समर्पणेन सह आत्मवतः महापुरुषस्य शरणं व्रज। तेन प्रेरितो भूत्वा कर्म स्वतः भवितुं लगिष्यति। समर्पणेन साकं कर्मफलत्यागस्य महत्त्वं वर्णयन् कथयति श्रीकृष्णः। श्रेयो हि ज्ञानमभ्यासाच् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिरनन्तरम्। केवलं चित्तस्य निरोधनस्य अभ्यासात् ज्ञानमार्गेण कर्मणि प्रवृत्तिः श्रेष्ठा अस्ति। ज्ञानमार्गमाध्यमेन कर्मणः कार्यरूपप्रदानापेक्षया ध्यानं श्रेष्ठमस्ति। कुतो हि ध्याने सदेष्टः सन्तिष्ठते। ध्यानादपि समस्तकर्मणां फलत्यागः परमोत्तमः। यतो हीष्टं प्रति समर्पणेन सह योगोपरि दृष्टिं धारयन् कर्मफलत्यागेन तस्य साधकस्य योगक्षेमयोः दायित्वम् इष्टस्य सम्भवति। अत एवोक्तं त्यागेन सह तत्कालमेव परमशान्तिं समासादयति। इदानीं यावत् योगेश्वरः श्रीकृष्णः समुपदिष्टवान् यत् अव्यक्तोपासनां कर्तॄणां ज्ञानमार्गेभ्यः समर्पणेन साकं कर्मकर्ता निष्कामकर्मयोगी वरिष्ठः। उभौ अपि एक एव कर्म कुरुतः, किन्तु
ज्ञानमार्गिणः पथि व्यवधानाधिक्यम् अस्ति। तस्य लाभालाभयोः दायित्वं साधकोपरि एव अवलम्बते। यदा तु समर्पितभक्तस्य लाभालाभयोः दायित्वम् इष्टोपरि भवति निर्भरम्। अतएव सकर्मफलत्यागद्वारा शीघ्रमेव शान्तिं संलभते। साम्प्रतं शान्तिप्राप्तस्य पुरुषस्य लक्षणं ब्रवीति योगेश्वरः। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखः क्षमी। अनेन प्रकारेण शान्तिं प्राप्तः यः पुरुषः सर्वभूतेषु द्वेषभावविवर्जितः सर्वस्य जीवसमूहस्य प्रेमी कारणरहितः दयावान् अस्ति, ममतामुक्तः अहङ्कारशून्यः सुखदुःखयोर्प्राप्तौ समः क्षमाशीलश्च भवति। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः। यो निरन्तरं योगस्य पराकाष्ठया संयुक्तः अस्ति, लाभे हानौ च सन्तुष्टः वर्तते, तथा मनसा सहितमिन्द्रियं शरीरं च वशमानीय दृढनिश्चयोऽस्ति। मय्यर्पितमनाः बुद्धिश्च स भक्तः मे प्रियः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः। यस्मात् कोऽपि जीवः उद्वेगं नहि प्राप्नोति, यः स्वयमपि न कस्मादपि जीवाच्च खिद्यते, हर्षसन्तापभयादिसमस्तविक्षोभेभ्यः मुक्तोऽस्ति, स भक्तः मे बहुप्रियः। साधकानां कृते श्लोकः अयम् अतीव उपयोगार्हः। तैः साधकैः उक्तविधिना वर्तितव्यम्, यत् तेषां व्यवहारेण कस्यापि प्राणिनः जीवस्य वा मानसे नोत्पद्येत् क्लेशः। एवमाचरणं साधकः कर्तुं शक्नोति, किन्तु इतरे जनाः नेत्थम् आचरिष्यन्ति। ते तु सन्ति संसारिणः, ते त्वग्निं वमिष्यन्ति, किमपि कथयिष्यन्ति, किन्तु साधनापथिकेन स्वहृदये तेषां कटुव्यवहारकर्तॄणां विषयेऽपि मनसि उद्विग्नेन न भवितव्यम्। चिन्तने ध्यानं संलग्नं भवेत्, क्रमविच्छेदो न भवेत्। उदाहरणार्थं, भवती राजमार्गोपरि नियमानुसारेण वामभागे चलति सति कश्चित् पीतमदिरः समायाति समक्षं, ततः स्वसुरक्षा भवतः दायित्वमस्ति। अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। यः पुरुषः निवृत्ततर्षः सर्वथा पूतोऽस्ति, दक्षः अर्थात् आराधनायाः विशेषज्ञोऽस्ति, नाम एवं
नहि चोरयति तत्र दक्षोऽस्ति। श्रीकृष्णानुसारेण कर्म एकमेवास्ति यत् नियतं कर्म, आराधना चिन्तनं तस्मिन् दक्षता। यहाँ वादी प्रतिवादिभ्यां पृथगस्ति, दुःखानुन्मुक्तोऽस्ति, सर्वारम्भान् त्यक्तवान् सत्यागी मम बहुप्रियोऽस्ति। करणाय कापि क्रिया तद्द्वारा आरम्भणाय न किञ्चित् अवशिष्यते। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः। यो न कदापि हृष्यति न द्वेष्टि न शोचति न कामयते, यः शुभाशुभ समस्त कर्मणां फलस्य अस्ति त्यागी। यत्र कोऽपि शुभः नास्ति पृथक् अशुभः अपि न शेषोऽस्ति, भक्तेः एतत् पराकाष्ठायुक्तः सः पुरुषः मम बहुप्रियोऽस्ति। समः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः संगविवर्जितः। यः पुरुषः शत्रौ मित्रे च माने तथा अपमाने च समः अस्ति, यस्य अन्तःकरणस्य वृत्तयः सन्ति सर्वथा शान्ताः, यः शीते तापे च सुखदुःखादिद्वन्द्वे समः आसक्तिरहितः च अस्ति, तथा तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः। यः निन्दां स्तुतिं च समानं मन्यते, मननशीलतायाः च चरमसीमां सम्प्राप्य यस्य मनसा सहितमिन्द्रियमण्डलं शान्तं जातं वर्तते, येनापि केन प्रकारेण शरीरस्य निर्वाहे सदैव सन्तुष्टः, यः स्वनिवासस्थाने न मनोयोगेन निवसति प्रत्युत ममतारहितोऽस्ति, भक्तेः पराकाष्ठां सम्प्राप्तः सः स्थिरबुद्धियुक्तः पुरुषः ममाधिकप्रियः। ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियाः। ये जनाः मयि परायणाः सन्तः हार्दिकश्रद्धया युताः उपर्युक्ताम् इमां धर्ममयी सुधां सम्यक् सेवन्ते, ते भक्ताः मम अतिशयप्रियाः। निष्कर्षः। गताध्यायस्य अन्ते योगेश्वरेण कृष्णेन उदीरितमासीत् यत् अर्जुन त्वदतिरिक्तं मां न कश्चित् प्राप्तवान् न च प्राप्स्यति यथा त्वं दृष्टवान्, किन्तु यः कोऽपि अनन्यभक्त्या सानुरागं मां भजति सः त्वादृक्षः एव मां द्रष्टुं शक्ष्यति, तत्त्वतः मां ज्ञास्यति, मयि च प्रवेशं लप्स्यते। अर्थात् परमात्मा ईदृशी सत्ता अस्ति यदुपलब्धिः सम्भवा। अतः अर्जुन भक्तो भव। अर्जुनः अस्मिन् अध्याये प्रश्नं कृतवान् आसीत् यत्
भगवन् अनन्यभावेन ये भवतश्चिन्तनं कुर्वन्ति अपरे च ये अक्षरमव्यक्तम् उपासते तयोः कः उत्तमः योगवेत्ता अस्ति? योगेश्वर कृष्णः उत्तरितवान्, यदुभौ मां प्राप्तुमर्हतः। कुतो हि अहमव्यक्तस्वरूपोऽस्मि, किन्तु यः इन्द्रियाणि वशमानीय मनः सर्वतः समाकृष्य अव्यक्ते परमात्मनि सन्ति आसक्ताः, तेषां पथि क्लेशविशेषो वर्तते। यावत् देहस्य आभासः अस्ति तावत् अव्यक्तस्वरूपस्य प्राप्तिः दुःखपूर्णा वर्तते। यतो हि अव्यक्तस्वरूपं तु चित्तनिरोधानन्तरं विलयकालमेव लप्स्यते। तस्याः प्राप्तेः पूर्वमेव तस्य साधकस्य शरीरमेव मध्ये भवति बाधकम्। अहमस्मि अहमस्मि प्राप्तिर्मे लक्ष्यम् इति वारं वारं कथयन् स्वशरीरस्य सम्बन्धं स्मारं स्मारं लक्ष्यात् परावृतो भवति। तस्य स्खलनस्य अधिका संभावनास्ति। अतः अर्जुन, त्वं सम्पूर्णं कर्मजातं मयि समर्पय। अनन्यभक्त्या मम चिन्तनं विधेहि। ये मम परायणाः भक्तजनाः सन्ति ते सकलं कर्मजातं मयि समर्प्य मानवशरीरधारिणं सगुणयोगी रूपिणं मम ध्यानेन तैलधारावत् निरन्तरं चिन्तनं कुर्वन्ति। तेषां संसारसागरात् शीघ्रमेव उद्धारकर्ता अहं भवामि। अतः भक्तिमार्गः श्रेष्ठः। अर्जुन, मयि मनो निधेहि। मनो न लगेत् तदापि लग्नस्य अभ्यासं कुरु। यत्रापि कुत्रचित् मनः पर्यटेत् ततः समाकृष्य निरोधय। एतदपि कर्तुम् असमर्थः चेत् त्वं तदा कर्म कुरु। कर्म एकैवास्ति, यज्ञार्थं कर्म। त्वं कार्यं कर्म कुर्वाणः भव, अपरं न किमपि कुरु। तावदेव कुरु, पारं मिलेद् वा न मिलेत्। यदि तदापि कर्तुम् असमर्थः असि तदा स्थितप्रज्ञस्य आत्मतत्त्वज्ञस्य महापुरुषस्य शरणं गत्वा सम्पूर्णकर्मफलत्यागं विधेहि। एवं कर्मत्यागात् त्वं परमशान्तिं लप्स्यसि। तत्पश्चात् परमशान्तिं प्राप्तस्य भक्तस्य लक्षणं वर्णयन् योगेश्वरः कृष्णः न्यगदीत्, ये सम्पूर्णभूतेषु द्वेषभावविरहिताः करुणायुक्ताः दयालवः ममताहङ्काराभ्यां विरहिताः ते भक्ताः मम बहुप्रियाः सन्ति। ये ध्यानयोगे निरन्तरं तत्पराः आत्मज्ञानिनश्च आत्मनि स्थिताः वर्तन्ते ते भक्ताः मम अत्याधिकप्रियाः सन्ति। यद्द्वारेण न कश्चित् उद्विज्जते, स्वयं न च केनापि खिद्यते, एवं भक्तः अधिकाधिकप्रियः। यः शुद्धः अस्ति, दक्षः अस्ति, व्यथाविरतः अस्ति, सर्वारम्भान् परित्यज्य यः परमं पदं लेभे, एतादृशः भक्तः मे नितान्तप्रियः। सम्पूर्णकामनानां त्यागकर्ता, शुभाशुभफलस्य चिन्ताविहीनो भक्तः मे प्रियः। यो निन्दास्तुतौ समानः, मौनश्चास्ति, मनसा सह यस्येन्द्रियदलः शान्तः, मौनः च जातः, यो जीवननिर्वाहे सन्तुष्टः, आवासस्थाने ममतारहितः अस्ति, देहप्रसाधने नास्ति यस्य आसक्तिः, एतादृशः स्थितप्रज्ञः भक्तियुक्तः पुरुषः मम प्रियः।
अनेन प्रकारेण 11 श्लोकतः 19 श्लोकं यावत् श्रीकृष्णः शान्तिप्राप्तस्य योगयुक्तस्य भक्तस्य जीवनोपरि प्रकाशम् अकरोत्, यः साधकेभ्यः परमोपादेयः। अन्ततः निर्णयं ददानः श्रीकृष्णः उक्तवान्, अर्जुन, ये अभवन् मयि परायणाः अनन्यश्रद्धया युताः पुरुषाः उक्तप्रकारेण धर्ममयं पीयूषं निष्कामभावेन सम्यक् प्रकारेण आचरणे प्रयुज्यन्ते, ते भक्ताः ममातिप्रियाः। अतः समर्पणेन साकं कर्मणि प्रवृत्तिः श्रेयस्करी। कुतो हि तस्य साधकस्य लाभालाभयोः सर्वं दायित्वम् इष्टः सद्गुरुः स्वस्कन्धोपरि आदधाति। अत्र श्रीकृष्णः स्वरूपस्थमहापुरुषस्य लक्षणं वर्णितवान्, तथा तेषां शरणगमनम् अत्यावश्यकं वदन् सन् स्वशरणमपि समागमनाय तेषां महापुरुषाणां समकक्षमेव आत्मानं घोषितवान्। श्रीकृष्णः एकः योगी महात्मा च आसीत्। अस्मिन् अध्याये भक्तेः श्रेष्ठता वर्णिता, अतः अध्यायस्य नामकरणं भक्तियोगः सर्वथोचितम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12 इति श्रीमत्परमहंसपरमानन्दस्य शिष्यस्वामी अडगडानन्दकृते श्रीमद्भगवद्गीतायाः यथार्थगीताभाष्ये भक्तियोगो नाम 12 हरिः ॐ तत्सत्।